भगवन्चामकेशकन्दं पुष्टिवर्धनं भूर्वार्गबन्धनां नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिवाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जय सर्वेशाय सदाशिवं महादेव ओम नमः शिवाय जातवेद सुनवान सोममराधि निदहादिवेदः सनपुरुषत् कात्यायनाय विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् महादेवी से विद्महे विष्णु भ्यो नमः भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः साय च कूल्याय च नमः पार्याय च नमः हिरण्याय च परमक्षाय च नमः किलुंशिलाय च क्षयनाय च नमः कपद्मिने च कुलत्तये च नमो गोष्ठ्याय च दीक्षाय च नमः सल्प्याय च गेष्ट्याय च नमः काष्ट्याय च कपरेष्ठाय च नमो प्रवैयाय च निवेष्ट्याय च नमः संध्याय च रजस्याय च नमः सुष्ट्याय च हरिष्ट्याय च नमो लोभ्याय च लभ्याय च नमः सूर्याय च सूर्याय च नमः संध्याय च सत्याय च नमः परगरमानाय च नमो देवानां